अलदेशकम् भगवत्वैभवम् सान्द्रानन्दावबोधात्मकम अनुपमितं कानदेशावदिव्यं निर्मोक्तं नित्यमुक्तं निगमशदसहस्रेण निर्भास्यमानं अस्पष्टं दृष्टमात्रे पुनरुरुपुरुषार्थात्मकं ब्रह्मतत्त्वम् तत्तावद्भाति साक्षात् गुरुपवनपुरे अन्दभाग्यम् जनाना एवं दुर्लभ्य वस्तुन्यपि सुलभतया हस्तलब्धे यदन्यत् तन्वा वाचादिया वा भजति भद जनः स्फुटेयम् एते तावद्वयं तु स्थिरतरमनसा विश्वपीडापहत्यै निःशेषात्मानमेनम् गुरुपवनपुरादीशमेवाश्रयामः सत्त्वम् यत्तत्पराभ्याम् अपरिकलनतो निर्मलम् तेन तावत् भूतैर्भूतेन्द्रियैस्ते वपुरुति बहुशः श्रूयते व्यासवाक्यम् तत्स्वच्छत्वाद् स्वच्छत्वाद् यदच्चादित तस्तारे श्रुतिमति मधुरे सुग्रहे विग्रहे ते निष्कंपे निपूर्णे निरवधि परमांद पीयूष निर्लीनानेकमुक्तावली सुभगतमे निर्मल ब्रह्मसिन्धो कल्लोल्लासतुल्यं कलु विमलतरं सत्त्वमाहुस्तदात्मा कस्मान्नो निष्कलस्त्वं सकल इति वचः त्वत्कलास्वेव भूमन् निर्व्यापारोऽपि निष्कारणमज भजसे यत्क्रियामिक्षणाख्या ಪ್ರಕೃತಿರಸತಿ ಕಲ್ಪಿ ಕಲ್ಪತಿ ಕಾಲೇ ತ ಶುದ್ಧ ಕಮಿ ತಮದಿರೋ ದಾಯಕ ಸತ್ವ ಸ್ವಮಹಿಮ ಸ್ವಹಿಮ ವಿಭವಕುಂಟ ವೈಕುಂಠ

कष्टा ते सृष्टिचेष्टा बहुधर भव केदवहा जीववाजा इत्येवं पूर्वमालोचितमजितमया नैव मद्याभिजाने नो चेत् जीवा कथं वा मधुरतरमिदं त्वपश्चित्र सार्धं नेत्रैः श्रोत्रैश्च पीत्वा परमरस सुधाम्बो दिपोरे नम्राणां सन्निधम् मत्ते सततम अपि पुरस्तैरण अभ्यर्तितान अभ्यर्तान कामान जश्रम वितरति परमानंदसांद्राम सांद्राम गदिम च इत्तम निस्से शलभ्यो फलह पारिजातो हरे त्वं शुध्रं तं शक्रवाटी द्रुमभिलक्षति व्यर्थमर्थे व्रजोऽयं कारुण्यात् काममन्यं ददति खलु परे स्वात्मदस्त्वं विशेषात् ऐश्वर्यादीशतेऽन्ये जहति परजने स्वात्मनोऽपि ತ್ವಯ್ಯುಚ್ಚೈರಾರಮೇ ಪ್ರತಿಪದ ಮಧುರೆ ಚೇತನಸ್ಪೀಥ ಭಾಗ್ಯಾಂ ಚಾತ್ಮೇಲ ಗುಣಗಣಾಧಾರ ಶೌರೆ ನಮಸ್ತೆ ऐश्वर्यं शङ्करादीश्वर विनियमनं विश्वते संहारि वीर्यं विमलमपि यशो निपृह एषोपगीतम् अङ्गा सङ्गा सदा श्रेरकिलविदसि न क्वापि ते सङ्घवार्ता तत्त्वादाकारवासिन् मुरहर शब्द मुख्याश्रयोऽसि सर्वत्र गोविन्दनाम கீத்தனம் கோவிந்த கோவி